नमस्कारः। मम नाम श्रीविद्या। संस्कृतभारती IIT रुर्की मध्ये मौखिकपरीक्षार्थं चतुर्थं विषयः अत्र प्रेषितुम् इच्छामि। चतुर्थः विषयः अस्ति कथा। कथायाः शीर्षकः चतुरः वृद्धः। एकः वृद्धः बुभुक्षा आसीत्। किञ्चित् दूरे एकः आम्रफलवृक्षः अपश्यत्। वृद्धः अचिन्तयत्, अहं कथम् आम्रफलं स्वीकरोमि, कथम् उपरि गच्छामि, वृक्षः उन्नतः, अहं कथम् उपरि गच्छामि, किं करोमि। तत्समये वृद्धः एकम् उपायम् अकरोत्। वानराः वृक्षस्य उपरि वानराः आसन्। वृद्धः पाषाणखण्डान् स्वीकृत्य वानरस्य उपरि अक्षिपत्। वानराः कुपिताः अभवन्। वानराः आम्रफलानि स्वीकृत्य वृद्धस्य उपरि अक्षिपन्। वृद्धः सन्तोषेण आम्रफलानि अखादत्। कथायाः नीतिः: सोत्साहानां नास्त्यसाध्यं नराणाम्। धन्यवादः।